हरि ओम नमस्ते रुद्रमण्यवूतोतेखवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवातनुरघोरापापकाशिनी दयानस्तन्वाशन्दमया विरिशन्त जामि घुङ्गिरिशन्दहस्तेभिः वर्षस्तवे शिवाङ्गिरित्रतां गुरु माहिग्मुंसीः पुरुघं जगतः शिवेन वचसा त्वा गिरिशाच्छाप्पदामसि तानः सर्वमिज्जगदयक्ष्मग्मो सुमना असत हरि ओम नमस्ते रुद्रमण्यवूतोत इखवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवातनुरघोरापापकाशिनी दयानस्तन्वाशन्दमया गिरिशन्दाभिजाकशीः जामि गुङ्गिरिशन्दस्ते विवर्गस्तवे शिवाङ्गिरित्रदां गुरु मायिपोषे पुरुघं जगता शिवेन वचसा त्वा गिरिशाच्छाप्पदामसि यथा नः सर्वमिज्जगदयक्ष्मग्मो सुमना असद अधियमूतदधिवक्ता प्रथमोदेव्योऽभिगगा आयुश्च सर्वाञ्जम्बयन् सर्वाश्च जातु धान्योधराचीः परासुवा अतोजसाम्रो अरुण उदौ ग्रहो सुमङ्गलः जय जय नभो रुद्र अभितो दिक्षुजुरिताः सहस्रशो वैशाम्भुवेण इमहे असौजो सर्वदिनीलग्रीवोऽभिलोहितः उदयनं गोपादृशरन्नदशरन्नुदहारजहासदृष्टोमृणयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुके अधो जे अस्य सर्वाणो हन्तेत्योकरन्नमः प्रमुञ्चदन्वनस्त्वमुभयोरात्न्योर्जाम्ब चाश्च देयस्थैकवहापरादामगमुद्वप विजयन्दनो गवर्धिनोऽभिशल्यो बाणवां उत अनेशन्नस्य जा इखव आहुरस्य जाते हे द्रम्ये दृष्टमास्ते बभूवदे धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्मनो हेतिरस्मान् प्रणक्तु विश्वतः अतो ज इकोदिस्तवारे अस्मन्निदेहितम् अवतद्यदनुष्वग्भो सहस्राक्षजदे कुदे निशीर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धृतवे उपाभ्यामुदते नमो बाहुव्यान्दवधन्वरे मानो महन्दमुदमानो अर्भकम्मान क्षन्दमुदमान उक्षितम् मानोऽब्बधीः वितरं मोदमादरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुगे मानो गोपमानो श्वेभुरेरिकः मानोऽवीरान्नुरभाविनोऽपदीरहविगमन्तः सदमुद्वाहवामहे नमो हिरण्यवाहवे सेनान्ये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां मदये नमो नमः शर्मञ्जराय द्विगीमदे पदीनां मदये हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो बुभ्लिष्याव्याधिनिन्नानां पदये नमो नमो भवस्यहेत्ये जगतां पदये नमो नमो रुद्राया तदायिने क्षेत्राणां पदये नमो नमः सूताया हन्त्येपनानां पदये नमो नमो रोहितास्तपदये वृक्षाणां पदये नमो नमो भुवन्तये पारिवस्कृतायो खदीनां पदये नमो नमो मन्द्रिणे पाणिजायक्षाणां पदये नमो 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 नम उच्चैर्घोघाय क्रन्दयेदेवतीनां पदये नमो नमः कृत्स्नाय दयाधावते स्तवनां पदये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पदये नमो नमो निभङ्गिने ककुपास्तेनानां पदये नमो नमो निजैरवे परिचरायारण्यानां पदये नमो नमो भञ्जते परिवञ्चते स्थायूनां पदये नमो नमः निखङ्गिन इगुदे मदेत्स्कराणां पदये नमः।
श्रेकाभ्यो जिगाग्वसद्मोष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्जरभ्यो विक्रन्तानां पतये नमः नम उष्णीखिने गिरिजराय कुलुञ्जानां पतये नमो नम इगुमद्भ्यो धन्वाभ्यश्चो नमो नम आतन्वानेभ्यः प्रतिदानेभ्यश्चो नमो नम आयच्छद्भ्यश्चो नमो नम विश्रेद्यभ्यद्भ्यश्चो नमो नमः स्वपद्भ्यो जागृद्भ्यो नमो नमः शयानेभ्य आसीनेभ्यो नमो नमस्तिष्ठद्भ्यो धावद्भ्यो नमो नमः सभाभ्यः सभापद्भ्यो नमो नमोऽश्वेभ्यो श्वपद्भ्यो नमो नम आभ्यादिनेभ्यो विविध्यन्तेभ्यो नमो नम उगणाभ्यस्त्रकुहतेभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो प्रातेभ्यो प्रातपदिभ्यो नमो नमो कृत्सेभ्यो कृत्सपदिभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमः नमः सेनाभ्यः सेनानिभ्यो नमो नमो रथिभ्यो अरथेभ्यो नमो नमः क्षत्रभ्यः सङ्ग्रहीतृभ्यो नमो नमो महद्भ्यो अर्वाकेभ्यो नमः नमस्तक्षभ्यो रथकारेभ्यो नमो नमः कुलालेभ्यः कर्मारेभ्यो नमो नमो लिखादेभ्यः वृञ्जिष्ठेभ्यो नमो नमः श्वनिभ्यो मृगेभ्यो नमो नमः श्वभ्यः श्वपदिभ्यो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शिरिकण्ठाय च नमः कवर्दिने च वित्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिविष्टाय च नमो मेदुष्टमाय च घुमते च नमो रस्वाय च पामनाय च नमो बृहते च परिगीयसे च नमो वृत्ताय च संहृदे च नमो ग्राय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्राय च शिभ्याय च नम ऊर्म्याय च स्वन्याय च नमो नादेयाय च द्विप्याय च नमोच्चेष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च बगलवाय च नमो जगन्याय च विज्ञाय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षम्याय च नमः श्लोक्याय चावसान्याय च नम उर्वर्याय च खल्याय च नमोपन्याय च क्षाय च नमः श्रवाय च प्रतिश्रवाय च नम आशुघेराय चाशुरथाय च नमः शूराय चावभेदिने च नमो विल्मिने च कवचिने च नमोपर्मिणे च परोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुव्याय च हनन्याय च नमो तृष्णवे च प्रमृषाय च नमो निगङ्गिने च बुधिमते च नमस्तीक्ष्णेखवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च बुधियाय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च द्विप्याय च नमोच्चेष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च बगलवाय च नमो जगन्याय च विज्ञाय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षम्याय च नमः श्लोक्याय च वसान्याय च नमो उर्वर्याय च खल्याय च नमो बन्याय च क्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुघेनाय च नमः शूराय च वभेदिने च नमो विल्मिने च कवचिने च नमो पर्मिणे च बरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुव्याय च हनन्याय च नमो तृष्णवे च प्रमृषाय च नमो निखङ्गिने च बुधिमते च नमस्तीक्ष्णेखवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथियाय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वीत्र्याय चादप्याय च नमो मेघ्याय च विद्युतीयाय च नमो प्रख्याय च वर्ख्याय च नमो पात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रेवदाय च दूरेवदाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च
नमः वर्जाय च वर्जाय च नमः प्रसरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शक्व्याय च फेन्याय च नमः सिकदियाय च प्रवाह्याय च नमः मूशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपदयाय च नमः वृज्याय च कोष्ठ्याय च नमः स्थल्याय च नमः केश्याय च नमः हृदयाय च निवेक्त्याय च नमः काट्याय च वरिष्ठाय च नमः शुक्याय च हरत्याय च नमः पाग्गुसभ्याय च रस्याय च नमो लोक्याय चोलभ्याय च नमः उर्व्याय च सुरभ्याय च नमः वरणाय च वरणशदाय च नमः उद्भ्रमाणाय च विघ्नते च नमः आभिधते च प्रगिधते च नमः इकुकृत्वा धनुकृतपिशौ नमो नमो महागिरिगेभ्यो देवानाग्मूरदेभ्यो नमो विचिन्मद्गेभ्यो नमो क्षणद्गेभ्यो नमः आनिरेहदेभ्यः द्रापे अन्धसुस्पते दरिद्रनीलरोहित आसाम्रजानामेकाम्बशूनां माभिर्मारुङ्मोचनः किञ्चनाममद हेमा रुद्राय दवसे कपर्दिने क्षद्वीराय प्रवरामहेमदेः यदा शमसदीपदे चतुपदे विश्वंविष्टङ्ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवातनोः शिवा विश्वाहा वेगजे शिवा रुद्रस्य वेगजे दयानो मृडजीवसे परिणो रुद्रस हेतुर्गुणं तु परितिवेक्षे धर्मतिरघायोः अवस्थिरामगवद्भिस्तनुपमेढ्वस्तोकायतनयाय मृड वेढुष्टम शिव तम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिम्बसान आचर पिनाकं विव्रदागहे विकीर्द्रपिलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगो हेतयोन्यं स्मन्निवपन्दुदाः सहस्राणि सहस्रशो बाहुस्तवैतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्यम् एकाग्रसहस्रयोजने वधन्वानि धन्मसि अस्मिन् मत्यर्नवेन्दरिक्षे भवा अधि एकाग्रसहस्रयोजने वधन्वानि धन्मसि नीलग्रीवाः चितिगण्ठादिवग्गो रुद्रा उपसृताः एकाग्रसहस्रयोजने वधन्वानि धन्मसि नीलग्रीवाः चितिगण्ठाः शर्वा अधः क्षमाचराः एकाग्रसहस्रयोजने वधन्वानि धन्मसि जे वृक्षे कुशकञ्जरा नीलग्रीवाभिलोहिताः एकाग्रसहस्रयोजने वधन्वानि धन्मसि जय पदाम्बुदरक्षय ऐलभृदा आयु जय भूतानामधिपदय पिशिका सह कवर्दिनः एकाग्रसहस्रयोजने वधन्वानि धन्मसि जय पदाम्बुदरक्षय ऐलभृदा आयुर्जुदः एकाग्रसहस्रयोजने वधन्वानि धन्मसि जय तीर्थानि प्रचरन्ति दृगास्तानि गङ्गिनः एकाग्रसहस्रयोजने वधन्वानि धन्मसि जन्ने कुपियुजन्ति पात्रे कुपिपदो जनान्न एकाग्रसहस्रयोजने वधन्वानि धन्मसि ज एतावन्तशभूयाग्रसशतिशो रुद्राब्धस्थिरे एकाग्रसहस्रयोजने वधन्वानि धन्मसि नमोऽस्तु रुद्रेभ्यो नमोऽस्तु रुद्रेभ्यो जयति विजयखाम्बरेकमेकवः तेभ्यो दश प्राचीर्दशक्षिणा दश प्रतीचीर्दशोतिशीर्दशोर्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृणयन्तु ते जन्विग्मोश्चनोद्वेष्टितमे खाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जेन्दरिक्षे जे खाम्बात इकवः तेभ्यो दश प्राचीर्दशक्षिणा दश प्रतीचीर्दशोतिचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृणयन्तु ते जन्विग्मोश्चनोद्वेष्टितमे खाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्याञ्जय खामन्नमिगवः तेभ्यो दश प्राचीर्दशक्षिणा दश प्रतीचीर्दशोतिचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृणयन्तु ते जन्विग्मोश्चनोद्वेष्टितमे खाञ्जम्बे दद्मः स्वाहा भुवा भूः ॐ त्र्यम्बकञ्जचामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्।